एते भूमिभारकाः एतेषां मयोदेना ब्रह्मकर्म समारभे देवी गायत्री दुर्गप्राणायामे विनियोगः ॐ भुवः ॐ शुभः ॐ महः ॐ जनः ॐ शुभः ॐ सत्यमो नस्तर्वरेण्यं भर्गो देवस्य धीमहि धियो यो न प्रचोदयात् ॐ आपो ज्योतिरसमृतं ब्रह्म भूर्भुवस्सुः मनसुरो ममानु यजमान शोभार्थ नमस्तदक्षे द्वारा श्री परमेश्वरमुद्दिश्य श्री परमेश्वर प्रीत्यर्थं शुभाभ्यां शुभे शोभन मुहूर्ते श्री महाविष्णोः आज्ञया प्रवर्तमानस्य अद्य ब्रह्मणः द्वितीयपदार्धे श्वेतवराह कल्पे वैवस्वतमन्वन्तरे कलियुगे प्रथमपादे जम्बूद्वीपे भरतवर्षे भरतखण्डे मेरोर्दक्षिणदिग्भागे त्रिशैलस्य आग्नेयप्रदेशे कृष्णा कावेर्योर्मध्यप्रदेशे नागलाम्बिकादेवी समेता श्री नागलिंगेश्वरस्वामी देवालयेषु मानसा देवी मन्दिरसन्निधौ अस्मिन् वर्तमानेन व्यवहारिकचान्द्रमानेन प्रभवानि 60 संवत्सराणां मध्ये क्रोधिनाम संवत्सरे उत्तरायणे वसुन्धरो वैशाखमासे शुक्लपक्षे पौर्णम्यां बृहस्पतिवासरे विशाखा नक्षत्रे शुभनक्षत्रे शुभयोग शुभकर्ण एवं गुण विशेषण विशिष्टायां शुभतिथौ श्रीमान् श्रीमतः यजमानस्य गोत्रोद्भवस्य कालवेल्लि गोत्रोद्भवस्य श्रीनिवासराव नामधेयस्य धर्मपत्नी समेतस्य अरुणकुमारी नामधेयस्याः या చెప్పండి గోత్రాలు చెప్పారు కదా స్వామికి చెప్పండి మమ అస్మాకం సహ కుటుంబానాం సబాంధవానాం సపరివారాణాం క్షేమ స్థైర్య ధైర్య విజయ వీర్య అభయ ఆయు ఆరోగ్య ఐశ్వర్య అభివృద్ధి సిద్ధ్యర్థం ధర్మార్థ కామ్య మోక్ష చతుర్విధ ఫల పురుషార్థ సిద్ధ్యర్థం మమ జాతక రీత్యా గోచార రీత్యా ఆదిత్యాది నవగ్రహ దోష ప్రసాద ఫల సిద్ధ్యర్థం ఏ గ్రహాः అరిష్ట స్థానేషు స్థితాः స్థైః క్రియమాణ కరిష్యమాణ వర్తమాన వర్తిష్యమాణ సూచిత భావిత ఆగామి సర్వారిష్ట దోష పరిహార ఫల సిద్ధ్యర్థం మమ గృహేషు అష్టలక్ష్మి నివాస సిద్ధ్యర్థం శ్రీ మహాలక్ష్మి అనుగ్రహేణ ధన కనక వస్తువాహన అష్టైశ్వర్య కోశాగారాది ధన సంపూర్ణత సిద్ధ్యర్థం మమ సహ కుటుంబానాం బాలసర్పదోష సర్పదోష పరిహార సిద్ధ్యర్థం మానసాదేవి అనుగ్రహ సిద్ధ్యర్థం వైశాఖ మాస పౌర్ణమ్యాం విశేషతః మానసాదేవి ప్రీత్యర్థం క్షీరాభిషేకం కర్మ కరిష్యే అదా క్షీరభాండదేవత పూజాంచ కరిష్యే ఆదౌ నిర్విఘ్నేన పరిసమ అవాప్యర్థం మహాగణాధిపతి పూజాంచ కరిష్యే అదా కలశ ఆరాధనం కరిష్యే కలశం गन्धपुष्पाक्षतैरुद्रस्यास्तेनाचार्या कलशस्य मुखे विष्णुकण्ठे रुद्रसमास्थिता मूले तत्र स्थितो ब्रह्मा मध्ये मातृकलास्थिता मुखमृदुसागरा सर्वे सुप्तद्वीपा वसुन्धरा ऋग्वेदो यजुर्वेदो सामवेदो यत्रवणः केशिता सर्वे कलशां समास्थिता आकलशे सुधावदे पवित्रे परिशुद्धते वृद्धे नित्येषु उच्यते आभवायुधं सर्वविष्टाभूतान्यापप्राणाव आवकुसुमापो नमापो मधमाव मन्त्राडापो विराडाव स्फुराडाव सुधामुद्रा प्रज्योतिष्ठा वैदुपुत्रा वर्तमान सर्वा देवता माभो भूर्भुवस्वरा भों गंगे जमुने देवा गोदावरी सरस्वती नर्मदा सिंधु कावेरी जले नर्मदा कावेरी गंगा चक्षुवेंगा जगोदमे भागीरथी विख्याता पंचगंगा प्रकीर्तिता कलशोदकेन पूजा द्रव्यानि संप्रोक्ष देवोपकरणानि संप्रोक्ष आत्मानं संप्रोक्ष
देवान् विहनोः देहि भोगं योगपश्येम सूर्यमच्चरं समृदयं नडयाः नस्ते प्रथमं मे प्राणा अमृतमाव प्राणानेव धास्तानमुपक्वरे स्वामिन् सर्वजगन्नाथ यावत् पूजा अवसानकं तावत् प्रीति भावेन हरिद्राबिम्बे संसतितं गुरु हरिद्राबिम्बे संसति महागणाधिपति देवताभ्यो नमः ध्यायामि ध्यानं समर्पयामि आवाहयामि आसनं समर्पयामि नवरत्नगणिता हेमसिंहासनं समर्पयामि पादयोपाद्यं समर्पयामि हस्तयोर्घ्यं समर्पयामि मुखे आचमनीयं समर्पयामि उपचारिकस्नानं समर्पयामि वस्त्रार्धं नक्षतां समर्पयामि यज्ञोपवीतार्थं नक्षतां समर्पयामि अलङ्करणार्थं नक्षतां समर्पयामि मुखाय नमः ओं एकदन्ताय नमः ओं कपिलाय नमः ओं गजकर्णिकाय नमः ओं लम्बोदराय नमः विकटाय गणाध्यक्षाय नमः बालचन्द्राय नमः ओं गजाननाय नमः ओं मकरतुण्डाय नमः ओं शूर्पकर्णाय नमः ओं हेरम्बाय नमः ओं स्कन्दपूजाय नमः ओं सर्वसिद्धिप्रदायकाय नमः श्रीमन्महागणाधिपतिदेवताभ्यो नमः नानाविध परिमलपत्रपुष्प अक्षतानि समर्पयामि सर्वदेवानां धूपोऽयं प्रतिगृह्यतां गणपतये नमः धूपमाग्रापयामि दीपं दर्शयामि धूपदीपानन्तरं शुद्ध आचमनीयं समर्पयामि नैवेद्यं सत्यं वर्तेन परसिञ्चामि अमृतमस्तु अमृतोपसृणमसि स्वाहा महागणाधिपतये नमः अवसरार्थं कदलीफल नारिकेल खण्डद्वय निवेदनं समर्पयामि ओं प्राणाय स्वाहा ओं अपानाय स्वाहा ओं व्यानाय स्वाहा ओं उधानाय स्वाहा ओं समानाय स्वाहा ब्रह्मणे स्वाहा मध्ये मध्ये पानीयं समर्पयामि ताम्बूलं समर्पयामि कर्पूरनीराजनम् सूर्यसमप्रभा निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा मंत्रपुष्पं समर्पयामि प्रदक्ष नमस्कारां समर्पयामि साष्टांग नमस्कारां समर्पयामि अनेक कोटि नमस्कारं समर्पयामि यजमानस्य महागणाधिपति अनुग्रह प्रसाद फलसिद्धिरस्तु शतमानं भवति शतायुः सतेन्द्रिय आयुष्येवेन्द्रिये प्रतिष्ठते सर्वे भक्तजनाः महागणाधिपति अनुग्रह प्रसाद फलसिद्धिरस्तु तथास्तु शतमानं भवति शतायुः सतेन्द्रिय आयुष्येवेन्द्रिये प्रतिष्ठते महागणाधिपति अनुग्रह प्रसाद सिद्धिरस्तु तथास्तु देवाः तानि धर्माणि प्रथमान्यासनते हनागं महिमान् सिन्धत्र पूर्वे साध्या सन्ति देवाः गणपतिं यथास्थानं यथासुखं प्रवेशयामि शोभनार्थे क्षेमाय पुनरा आगमनाय च हरि आदित्यादि नवग्रह देवतामावाहयामि स्थापयामि पूजयामि जातवेदसेतनवाम सोममराति यतो निदः विरोधः धनं परिषद दुर्गा दुष्टा नावे हंसुन्दरिता तिग्नेः तामत्यवन्दां तपचाचुलन्तीं वैरोचनीं कर्मबलेषु दुष्टाः दुर्गां देवीं शरणमहं प्रपद्ये सुतरसतरसे नमः अग्नेः त्वं वारयानभ्योऽस्मान् सुस्यधरित दुर्गा निस्वाहा दोष्टवृत्ते बहुदान पूर्वे भवा लोकायतनयाय संयोः विश्वानिनो दुर्गः जातवेदसुप्रोद्वनावादुरिदानि वर्षे अग्नेऽर्तिर्वन्मनसा कृष्णानोः अस्माकं बोध्यपिता तनूनाः उत्तराशतकुं सहमानमुग्नमज्ञकुं हुयेमवरमाक्षदुष्टादु क्षणकर्षितु दुर्गार्विश्वाक्षामद्देवो धृता तिग्नेः प्रस्योषकमेभ्यो गणेषु धनाश्च दानं यस्तुतस्ते स्वाञ्चा आज्ञेतनुमं विप्रयस्वा सुभ्यं च शोभगवादयस्व गोदष्टिष्टमय ज्योतिषद्गन्धवेयं द्रविष्णारुणसञ्चरेम नाकस्य पुष्टमभिशंवसानो वैष्णवीं लोके हमादयन्तां राष्ट्रायणाय विद्महे कन्याकुमारी धीमहि तन्नो दुर्गे प्रचोदयात् अस्मिन् कलशे दुर्गामावाहयामि स्थापयामि पूजयामि हिरण्यवर्णां हरणीं सुवर्णरजतस्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावह तामावह जातवेदो लक्ष्मीमनुपगामिनीं यस्यां हिरण्यं विन्देयङ्गामस्वपूजानहम् अश्वपूर्वामृतमध्यामश्चनादप्रबोधिनीं श्रीं देवीं भगवये शीर्मा देवी सदां मां सोऽस्मितां हिरण्यप्राकारामार्द्रां जगन्तीं दुग्धां तर्पयन्तीं
पद्मेस्तदां पद्मवर्णां तामिवोपक्वयश्रियं सद्रां प्रभासां यथसा ज्वलन्तीं श्रियं लोके देवदुष्टामुधारां तां पद्मिनीं शरणमहं प्रपद्ये लक्ष्मीर्मेण सदा स्वां वृणे आदित्यवर्णे तपसोति जातो वनस्पतिस्तमरक्षोषवः तस्य बलानि तपसानुदन्तु मायान्तरायाश्च वाक्या लक्ष्मीः उमैतुमां देवजगच्चेतिस्तमननाशः चादर्भूतोऽस्मिरार्धेष्टिक्रीतमुख्यं ददातु मे शुक्तिवासामलां श्रेष्ठाफलक्ष्मीर्नाशयाभ्यम् अभूतमधुमुख्यञ्च सर्वार्निन्दुतमे गृहात् गन्धद्वारान्तरादृशादित्यपुष्टाङ्गरीषणेये ईश्वरेवं सर्वभूतानां तामिवोपक्वयश्रियं श्रीर्मे भजतो अलक्ष्मीर्मे वस्तुतो मनसकाममाकोतिं वादसत्यमधीमहे अशूनागमरूपमन्नस्महि श्रीगदाग्निशः कर्तमेन प्रजाभूतामयि सन्तमकर्तमान् प्रियं वासयमे कुले मातरं वत्वमालिनीम् आपसृतन्तु ज्ञानचक्लेदवशमे गृहे श्रीदेवीर्मातरं प्रियं वासयमे कुले आर्द्रां पुष्करणीं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो ममावह आर्द्रां निकर्णीं निश्चम्बिकारां वत्वमालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावह रामावह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं प्रभूदङ्गावो दास्यो स्वाहात् विद्येयं पुरुषामहं महादेव्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मीः प्रचोदयात् अस्मिन् कलशे महालक्ष्मीमावाहयामि स्थापयामि पूजयामि ओम प्रणो देवी सरस्वती वाचे धुर्वाचनीमति धीनामगत्रीमतु वाग्देवी च विद्महे ब्रह्मपत्नी च धीमहि तन्नो वाणी प्रचोदयात् महासरस्वती मावाहयामि स्थापयामि पूजयामि अस्मिन् कलशे वरुणमावाहयामि तीर्थराजमावाहयामि अपामतिमावाहयामि मेरुपर्वतमावाहयामि कल्पवृक्षमावाहयामि सकलतीर्थाधिपतिदेवतामावाहयामि स्थापयामि पूजयामि नागरूपे च विद्महे जरत्कारुपत्नी च धीमहि तन्नो नागरूपे च विद्महे जरत्कारुपत्नी च धीमहि तन्नो मानसा प्रचोदयात् मानसा देवीमावाहयामि स्थापयामि पूजयामि आवाहि दक्षिणभाण्डदेवताभ्यो नमः श्री मानसा देवी देवताभ्यो नमः ध्यायामि ध्यानं समर्पयामि आवाहयामि आसनं समर्पयामि नवरत्नघटिता हेमसिंहासनं समर्पयामि पादयोः पाद्यं समर्पयामि हस्तयोः अर्घ्यं समर्पयामि मुखे आचमनीयं समर्पयामि उपचारिकस्नानं वा भविष्यामयोगवस्थानभूते तथातना अहेरुणाय दक्षसे योगस्य विदमोरदत्तस्य भादिकतेनः कुशुतीरवमातरः तस्मारङ्गमामवैशिक्षया जन्मताप जनयथाजनः शुद्धोदकस्नानं समर्पयामि स्नानानन्तरं शुद्ध आचमनीयं समर्पयामि अभिवस्त्रा आदुषां वृषाभिधेनो सुखकाः पूजमानः अभिचन्द्रावर्तवेनो हिरण्याभिस्वास्तनो देवसोमा वस्त्रान्तम् अक्षतां समर्पयामि यज्ञोपवेदं परमं पवित्र प्रजापते यस्य खजं वरस्तादौ आयुष्यमग्रं प्रथमं च शुभ्रं यज्ञोपवेदं फलमस्तु तेजः यज्ञोपवीतार्थम् अक्षतां समर्पयामि गन्धं गन्धद्वारान्दुरादर्शां नित्यपुष्टां करीशनेमीश्वरेकं सर्वभूतानां तामिवोपक्वये श्रियं दिव्यश्री चन्दनं समर्पयामि दिव्यश्री चन्दनं समर्पयामि आयनेते परायणे धूर्वारोहन्तु पुष्पनेः पुष्पं आयने ते परायणे धूर्वारोहन्तु पुष्पनेः तदाश्च पुण्डरीकानि समुद्रस्य ग्रहाय मे अलङ्करणार्थम् अक्षतां समर्पयामि पुष्पाणि पूजयामि ओं प्रकृत्यै नमः ओं विकृत्यै नमः ओं विद्याय नमः सर्वभूतहितप्रदाय नमः श्रद्धाय नमः विभूत्यै नमः सुरभ्ये नमः परमान्तिकाय नमः वाच्यै नमः पद्मनिलयाय नमः पद्माय नमः सुष्ठये नमः स्वाहाय नमः सुधाय नमः बुधाय नमः धन्याय नमः हिरण्मये नमः लक्ष्म्ये नमः नित्यपुष्टाय नमः विभावर्ये नमः मदित्ये नमः नित्ये नमः दीप्ताय नमः सुधाय नमः सुधारण्ये नमः कमलाय नमः कान्ताय नमः कामाक्षिण्ये नमः क्रोधनसम्भवाय नमः अनुग्रहप्रदाय नमः बुद्धये नमः अनघाय नमः शोकाय नमः ताय नमः दीप्ताय नमः लोकशोकविनाशन्ये नमः धर्मलयाय नमः करुणाय नमः लोकमात्रे नमः पद्मप्रियाय नमः पद्महस्ताय नमः पद्माक्षाय नमः पद्मसुन्दर्याय नमः पद्मोद्भवाय नमः पद्ममुखये नमः पद्मनाभप्रियाय नमः रमाय नमः पद्ममालाधराय नमः दीप्ये नमः पद्मन्ये नमः पद्मगन्धन्ये नमः पुण्यगन्धाय नमः सुप्रसन्नाय नमः प्रजाधामन्ये नमः प्रभाय नमः चन्द्रवदनाय नमः चन्द्राय नमः चन्द्रसहोदर्ये नमः चतुर्भुजाय नमः चन्द्ररूपाय नमः इंद्राय नमः दुष्यजलाय नमः आह्लादन्ये नमः शिवाय नमः शिवकर्ते नमः सत्ये नमः मलये नमः दारिद्र्यनाशन्ये नमः दैव्ये नमः सर्वोपद्रववारण्ये नमः नवदुर्गाय नमः काल्ये नमः ब्रह्म विष्णु शिवात्मिकाय त्रिकालज्ञानसम्पन्नाय भुवनेश्वरे नमः श्रीमहालक्ष्मीदेवता क्षीरभाण्डदेवताभ्यो नमः नानाविधपरिमलपत्रपुष्पाक्षतानि समर्पयामि वनस्पतिर्भवेद्दिव्ये नानागन्धे कृतमिदम् आग्रये सर्वदेवानां धूपोऽयं प्रतिगृह्यतां धूपमाग्रापयामि दीपं दर्शयामि शुद्ध आचमनीयं समर्पयामि नैवेद्यं ओं भूर्भुवस्सवः ओं उदानाय स्वाहा ओं समानाय स्वाहा ओं
ब्रह्मणे स्वाहा मध्ये मध्ये पानीयं समर्पयामि अय्या तांबूलं ताकि नमस्कारं चेसुकोंडि तांबूलं समर्पयामि ब्रह्मधो समर्पयामि रक्षां धारयामि। जय माता महारानी की जय। చెప్పండి ఆదిత్యం చంద్రభౌమౌ బుధ భృగుజాం భానుజం రాహుకేతు నత్వా నిత్యం త్రిసంధ్యం జగతో ఉదయ లయ స్థైర్య సంపత్తి హేతూన్ జ్యోతిశ్చక్రే అశ్వితారాడ్ గుడుగణ సహిత మేష రాశ్యాది రాశీన్ ఏతాన్ ఆసక్త మూర్తిన్ ఖచర సురవరాన్ భక్తితః ప్రార్థయామః। మంత్రపుష్పం సమర్పయామి ప్రదక్షిణ నమస్కారాన్ సమర్పయామి సాష్టాంగ నమస్కారాన్ సమర్పయామి అనేక కోటి నమస్కారం సమర్పయామి। శతమానం భవతి శతాయు పురుషస్తుతేంద్రియ ఆయుష్యేంద్రియే ప్రతిష్టతి మానసాదేవి అనుగ్రహ ప్రసాద ఫలసిద్ధిరస్తు తథాస్తు। पादयोः पाद्यं समर्पयामि हस्तयोः अर्घ्यं समर्पयामि मुखे आचमनीयं समर्पयामि। उपचारिकस्नानम् आपोदिष्टामयो भव स्नान ऊर्जे दधातना महेरणाय यक्षसे योगस्य वदमोदध अश्वभारयतेनः उषतीन मादः जनयधातनः ॐ हिरण्यवर्णां हरे